कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः अस्ति स्वस्तरुणीकराग्रविगलत्कल्पप्रसूनाप्लुतं वस्तु प्रस्तुतवेणुना दलहरि निर्वाणनिर्व्याकुलं तत्रस्तनिबद्धनिबिबिलसद्गोपीसहस्रावृतं हस्तन्यस्तन्नतावपर्गमखिलोदारं किशोराकृतिः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत माहात्म्यम्। कृष्णं नारायणं वन्दे व्रजप्रियं कृष्णं द्वैपायनं कृष्णं वन्दे पृथासुतम्। अतः प्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सुतमासीनमभिवाद्य महामतिं कथामृतरसास्वादकुशलः शौनको ब्रवीत्। शौनक उवाच अज्ञानध्वान्तविध्वंस कोटिसूर्यसमप्रभ सूताख्याहि कथासारं मम कर्णरसायनं। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासस्य वैष्णवैः क्रियते कथम्। इह घोरे कलौ प्रायो जीवश्चासुरतां गतः क्लेशक्रान्तस्य तस्यैव शोधने किं परायणम्। श्रेयसां यद्भवेच्छेय पावनानां च पावनं कृष्णप्राप्तिकरं शाश्वत साधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरुद्रुः स्वर्गसम्पदं प्रयच्छति गुरुप्रीतो वैकुण्ठं योगिदुर्लभं। सुत उवाच प्रीतिः शौनकचित्ते ते यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्त्योर्घवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधेष्यामि सावधानतया शृणु। कालव्यालमुखाग्रासत्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भासितम्। एतस्मादपरं किञ्चिन्मनः शुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते सुखे सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। सुखं नत्वा वदन् सर्वे स्वकार्यकुशलाः सुराः कथासुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधा राजा प्रप्रीयतां प्रपास्यामो वयं सर्वे श्रीमद्भागवतमृतं। क्व सुधा क्व कथा लोके क्व च क्व मणिर्महान् ब्रह्मरतो विचार्यैवं तदा देवान् जहासः। अवक्तां स्तां स विज्ञाय न ददौ स
कथामृतां श्रीमद्भगवती वार्ता सुराणामपि दुर्लभा राज्ञो मोक्षं तथा वीक्ष्य पुरा धातापि विस्मितः सत्यलोके तुलां बद्ध्वा तोलयत्साधनान् यजः लघुन्यन्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः मेनिरे भगवद्रूपं शास्त्रं भगवतं कलौ पठन्नात् श्रवणात् सद्यो वैकुण्ठफलदायकं सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकं सनकाद्यैः पुरा प्रोक्तं नारायणाय दयापरे सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकं सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरैः यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुरर्षिणां सप्ताहश्रवणविधिः कुमारैस्तस्य भासितः सौनक उवाच लोकविग्रहमुक्तस्य नारदस्य स्थितिरस्य च विधिश्रवे कुतः प्रीतिः संयोगः कुत्र तैः सह सुत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत् प्रोक्तं रहस्यं विचार्य च ये कदा हि विशालायां चत्वरः ऋषयो मलाः सत्सङ्गार्थं समायाता ददृशुस्तत्र नारदं कुमारावुचुः कथं ब्रह्मन्दिनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वदकारणं नारद उवाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमाद्विषु तीर्थेषु भ्रममाण इतस्ततः नापश्यं कुत्रचिर्शर्म मनः सन्तोषकारकं कलिना धर्ममित्रेण धारेयं बाधिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरभरिणो जीवा बारकः कूटभाषिणः मन्दसुमन्दमतयो मन्दभाग्याहु प्रदुत्तताः पाखण्डनिरताः सन्तो विरक्ताः सपरिग्रहाः तरुणिः प्रभुत्ताज्ञेः श्यालको बुद्धिदायकः कन्याविक्रयिणो लोभा दम्पतीनां च कल्कनम् आश्रमयवनैरुद्धस्तीर्थानि सरितस्तथा देवतायतनानि यत्र दुष्टैर्नष्टानि स्फुरसि न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नर कलिदावानलेनाद्य साधनं भस्मातं गतम् अट्टशूलाः जनपदाः शिवशूलाः दुजातयः कामिन्यकेशशूलिन्य सम्भवन्ति कलाविवाह एवं पश्यन् कलेर्दोषान् पर्यटन् वनिमहन् यामुनं तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः एका तु तरुणी तत्र निषण्णा खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे निःश्वसन्तवचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदति च तयोः पुरः दशदिक्षु निरीक्षन्ति रक्षितारं निजं वपुः विद्यमाना शतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः
दृष्टो वा दूराद् गतः सोऽहं कौतुकेन तदन्दिकं मा दृष्ट्वा चोत्थिता बाला विह्वला चाब्रवीद्वचः बालोवाच भवो साधो क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच काशी त्वं का विमौचेमा नार्यः का पद्मलोचनाः वदद्देवी सविस्तारं स्वस्वयः दुःखस्य कारणं बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयो मतौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गङ्गाद्याः सरितस्ये मामसेवार्थं समागताः तथापि न च मे श्रेयः सेवितायः सुरैरपि इदानीं शृणु मद्वार्तां सच्चित्स्त्वं तपोधनं वार्ता मे वितताप्यसि त्वं श्रुत्वा सुखमावह उत्पन्ना द्रविडेशाहं वृद्धं कर्णाटके गता क्वचित् महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकलेर्योगात् पाखण्डैः खण्डिताङ्गका दुर्लभाहं चिरं याता पुत्राभ्यां सह मन्दतां वृन्दावनं पुनः प्राप्य नवीनेन सुरूपिणीं जाताहं युवती सम्यक् प्रेष्ठरूपा तु सम्प्रताम् इमौ तु सहितावत्र सुतौ मे क्लिश्यत श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जडत्वं समायतौ तेन दुःखेन दुःखिता साहं तु तरुणे कस्मात् सुतौ वृद्धा विमौ कुतः त्रयाणां सहचारित्वा द्वैपरीत्यं कुतः स्थितं कटते जरठा माता तरुणौ तयया त्रणयां सहचारित्वा द्वैपरीत्यं कुतः स्थितं कटते जरठा माता तरुणौ तनया विति अतः शोचामि चात्मानं विस्मयाविष्टमानसा वदयोगनिधे धीमान् कारणं चात्र किं भवेत् नारद उवाच शृणुष्वा वहितावाले योगोऽयं दारुणः कलिः तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते साठयदुष्कर्मकारिणिः यिः सन्तो विषीदन्ति प्रहिक्ष्यन्ति ह्यसाधवः दत्ते धैर्यं तु ये धीमानि स धीरः पण्डितोऽथवा अपृश्यान्नवलोकेयं शेषभारकरीधर वर्षे वर्षे क्रमा जाता मङ्गलं नापि दृश्यते न त्वापि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नव तन्यं वृन्दावनं तेन भक्तिर्नृत्यति यत्र च अत्रेमौ ग्राहका भावान् जरामपि मुञ्चतः किञ्चिदात्मसुखेनेह प्रसुप्तिर्मन्यते नयो भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो ह्यशुचिकलिः प्रव्रेते तु कलौ सर्वसारः कुत्र गतो महान् करुणापरेण हरिणाप्य धर्म कथमिच्यते इमं मे संशयं छिन्धि त्वद्वचा सुखितास्म्यहम् नारद उवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यति यदा मुकुन्दो भगवान् मां त्यक्त्वा स्वपदं गतः तदिन्नात् कलिरायात् सर्वसाधनवादकं दृष्टो दिग्विजये राज्ञ दीनवच्छरणं गतः न मया मारणीयोऽयं सारङ्ग इव सारभोग यत्फलं नास्ति तपसा न योगेन समाधिना यत्फलं
फलं लभते सम्यक् कलौ केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुः रातैस्थापितवान् कलिजानां सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतो धुना पादार्थाः संस्थिता भूमौ बीजहीनास्तु सा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कलनोभेनं कथा सारस्ततो गतः अत्युग्रभूरिकर्माणो नास्तिका गौरवा जनाः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोधमहालोभतृष्णा व्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपः सारस्ततो गतः मनसश्चाज्जया लोभात् दम्भात् पाखण्डसंश्रयात् शास्त्रनभ्यसना चैव ध्यानयोगफलं गतं पण्डितास्तु कलित्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्षा मुक्तिसाधने न हि वैष्णवता कुत्र सम्प्रदाय पुरः सरा एवं प्रलयतां प्राप्तो वस्तु सारस्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः सुत उवाच इति त्वद्वचनं श्रुत्वा विस्मयं परं गता भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनक भक्तिरुवाच सुरर्षे त्वं हि धन्योऽसि मद्भाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परम् जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं च कलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिनारदसमागमे नाम प्रथमोऽध्यायः।